चित्रम् देवानामिति चित्रम् देवानामिति चित्रम् देवानामिति षडर्चस्य सूक्तस्य षडर्चस्य सूक्तस्य षडर्चस्य सूक्तस्य आङ्गिरसपुत्रः कुत्स ऋषिः आङ्गिरसपुत्रः कुत्स ऋषिः आङ्गिरसपुत्रः कुत्सऋषिः सूर्यो देवत सूर्यो देवत सूर्यो देवत त्रिष्टुप्छन्दः तिष्ठुप्छन्दः त्रिष्टुप्छन्दः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः चित्रम् देवानामुदगादनी एकम् चक्षुर्मित्रस्य वरुणस्याग्नेः चित्रम् देवानामुदगादनी एकम् चक्षुर्मित्रस्य वरुणस्याग्नेः चित्रम् देवानामुदगादनी कम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा आपृथिवी अन्तरिक्षम् सूर्य आत्मा जगतस्तस्तुषश्च आप्राद्यावापृथिवी अन्तरिक्षम् सूर्य आत्मा जगतस्तस्तुषश्च आप्रज्यावापृथिवी अन्तरिक्षम् सूर्य आत्मा जगतस्थस्तुषश्च सूर्यो ओ देवी मुष संरोचमानाम् मर्यो नयोष आमभ्ये एति पश्चात् सूर्यो ओ देवी मुष संरोचमानाम् मार्यो नयोषा आमभ्ये एति पश्चात् सूर्यो ओ देवीमुष संरोचमानाम् मद्यो न योषामभ्येति पश्चात् यत्रा नरो अदेवयन्तो अयुगानि वितन्वते प्रतिभद्राय भद्रम् यत्रा नरो अदेवयन्तो अयुगानि वितन्वते प्रतिभद्राय भद्रम् यत्रा नरो देवयन्तो युगानिवितन्वते प्रतिभद्राय भद्रं भद्र अश्वाहरितस्य सूर्यस्य चित्रा एतग््वा अनुमाद्या असह भद्र अश्वाहरितस्य सूर्यस्य चित्रा एतग््वा अनुमाद्या असह भद्र अश्वाहरित

नमस्यन्तो दिव आपृष्टमस्थु हरिद्या वा आपृथिवीयन्ति सद्यः हरिद्या वा आपृथिवीयन्त

परिद्यावा पृथिवीयं ति सज्जः तत्सूर्यस्य देवत्वं तन्महित्यं मध्या कर्तोर्वितं संजभार तत्सूर्यस्य देवत्वं तन्महित्वं मध्या संजभार तत्सूर्यस्य देवत्वम् तन्महित्वम् मध्या कर्तोर्विदतम् सञ्जभारि यदेदयुक्त हरितः सधस्तादाद्रात्रि वासस्तनुते सिमस्मै यदेदयुक्त हरित सधस्थाद्रात्रि वासस्तनुते सिमस्मै तन मेत्रस्य वरुणस्य भिचक्षे सूर्य रूपं कृणुते द्यो रूपस्थे तन मेत्रस्य वरुणस्य भिचक्षे सूर्य रूपं कृणुते द्यो रूपस्थे तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपम् कृणुतेद्यो रूपस्ते अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरितः सम्भरन्ति अनन्तमन्यदृषदस्य पाजः कृष्णमन्यद्धरित सम्भरन्ते अनन्तमन्यदृषदस्य पाज कृष्णमन्यद्धरितः सम्भरन्ति अनन्तमन्यदृषदस्य पाचः कृष्णमन्यद्धरितः सम्भरन्ते अनन्तमन्यदृषदस्य पाच कृष्णमद्यधरित संभरम ते अद्यादे एवा उदिता सूर्यश्च अद्यादे एवा उदिता सूर्यश्च अद्यादे वा उदिता सूर्यस्य निरंहसः पिबृता निरवद्यात् तन्न अमित्रावरुणो मामहन्तमदितिः सिन्धुः पृथिवी उद द्योः तन्न मित्रो वरुणो मामहन्ता मदिति सिन्धुः पृथिवी उदद्योः वरुणो मित्रोवरुणो मामहन्तमदितिः सिन्धुः पृथिवी उत द्योः ओम् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओम् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ॐ भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदि प्रचोदया मित्रमिति द्वयोर्मंत्रो इंद्र मित्रमिति द्वयोर्मंत्रो इंद्र मित्रमिति द्वयोर्मंत्रो औचत्स्य पुत्रो दीर्घतम ऋषि औचत्स्य पुत्रो दीर्घतम ऋषि औचत्स्य पुत्रो दीर्घतमऋषिः सूर्यो देवता तिष्ठुप्छन्दः सूर्यो देवता तिष्ठुप्छन्दः सूर्यो देवता त्रिष्टुप्छन्दः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः ओम् इन्द्रम् मित्रम् वरुणमग्निमा आहुरथ अदिव्यः स सुपर्णागरुत्मान इन्द्रौ मित्रम् वरुणमग्निमा आहुरथ अदिव्यः स सुपर्णो गरुत्मान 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 इन्द्रम् मित्रम् वरुणमग्निमा आहुरथ अदिव्यः स सुपर्णा गरुत्मान इन्द्रौ मेत्रम् वरुणमग्निमा आहुरथो दिव्यः स सुपर्णो गरुत्मान इन्द्रो मेत्रम् वरुणमग्निमा आहुरथो दिव्यः स सुपर्णो गरुत्मान एकम् सद्विप्रा आबहुधावदम् व्यग्निम् यमम् मा आदरिष्वा आनमाहुः एकम् सद्विप्रापहुथ वदम् त्यग्निम् यमम् मा आतरिष्वा आसमाहुः मा आतरिष्वा आनमाहुः मा आतरिष्वा आनमाहुः एकम् सद्विप्रा बहुधा वदम् त्यग्निं यम आतरिष्व आनमाहुः एकम् सद्विप्रा बहुधा वदम् त्यग्निं यम आतरिष्वा आनमाहुः एकम् सद्विप्रा बहुधा वदम् त्यग्निं यमम् मा आतरिष्वा आनमाहुः कृष्णम् नियानम् हरयः सुपर्णा अपो वसा आनादिवमुत्पतन्ति कृष्णम् नियानम् हरयः स्वपर्ण अपो वसा कृष्णम् नियानम् हरयः स सुपर्णा अपो वसा आनादिवमुत्पतन्ति हरयः सुपर्णा अपो वसा अनादिवमुत्पतन्ति हरयः सुपर्णा अपो वसा अनादिवमुत्पतन्ति आववृत्रम् स धना पृथिवी युध्यते ताववववववववववववृत्रम् स धना धृतस्यादि रुधवेव्योद्यते हं्सससुचिषित् हं्सससुचिषदित् एकस्य रुचो गौतमपुत्रो वा मदेवर्षिः हं्सससुचिषदित् एकस्य रुचो गौतमपुत्रो वा मदेवर्षिः हं्सससुतिषदित् एकस्य रुचो गौतमपुत्रो वा मदेवर्षिः सूर्यो देवका सूर्यो देवता सूर्यो देवता जगति छंदः जगते छंदः जगति छंदः महासौर पारायणे विनियोगः महासौर पारायणे विनियोगः महासौर पाराय विन विनियोग ओं हंस शुचि सद्वसुरक्ष सद्भोता वेदिशति दिधुरोण सत् हंस सुधिशद्वसुरक्ष सद्धोता वेदिशति <laughs>

सूर्यो देवता अनुष्टुप्छन्दः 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 महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः ॐ यत्त्वा सूर्यस्वर्भानुस्तमसा विद्यदासुरः म् यत्त्वा आसुर्यस्वद्भानुस्तमसा विद्यदासुरः ॐ यत्त्वा आसुर्यस्वद्भानुस्तमसा विद्यदासुरः अक्षे एत्र विद्यथा आमुग्ध भुवनान्यदिधयुः विद्यथा आमुग्धो भुवनान्यदिधयुः अक्षेत्र विद्याथा आमुद्धो भुवनाान्यति धयहु यदद्येत्येका उत्सूर्य इति तिस्रः यदद्येत्येका उत्सूर्य इति तिस्रः यद यद्येत्यका उत्सूर्य इति तिस्रः उद्वेति इति चतुस्त्रोर्धर्चश्च एतासाम मन्त्रणां उद्वेति इति चतुस्त्रोर्धर्चश्च एतासाम मन्त्रणां उद्वेति <laughs> इति चतुस्त्रोर्धर्चश्च एतासाम वरुणपुत्र वसिष्ठ ऋषि मैथ्रा वरुणपुत्र वसिष्ठ ऋषि मैथ्रा वरुणपुत्र वसिष्ठ ऋषि सूर्यो देवता सूर्यो देवता सूर्यो देवता त्रिष्टुप् छंदः त्रिष्टुप्छन्दः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः महासौरपारायणे विनियोगः यदद्यसूर्यब्रभोनागा उद्यन्मित्राय वरुणाय सत्यम् ॐ यदद्यसोर्यब्रवो नागा उद्यन्मित्राय वरुणाय सत्यम् ॐ यदज्जोर्यब्रवो नाग उद्यन्मित्राय वरुणाय सच्यम् वयन्देवत्रादितेऽ्यामतवप्रियासो अर्यमन् गृणन्तः वयम् देवतेऽस्य मतवप्रियासो अर्यमन् गृणन्तः वयम् देभत्रा अदिदेश्यामदव प्रियासो अर्यमन् गृणन्तः उत्सूर्यो बृहदर्चीम् शस्रेत्पुरुविश्वादनि ममानुषाणाम् उत्सूर्यो बृहदर्चीम् शस्रेत्पुरुविश्वादनि ममानुषाणाम् उत्सूर्यो बृहदर्चीम् शस्रेत् पुरुविश्वा जनिममानुषाणाम् समोदिवाददृशे रोचमानः क्रत्वा आकृतः सुकृतः कर्तृभिर्भूत् समोदिवाददृशे रोचमानः क्रत्वा आकृतः सुकृतः कर्तृभिर्भूत् समो दिवा दृशे रोचमा सुत कर्तुर्भूत सशर्य प्रतिपुरोन उद्गा स्तोमे एतसे सशूर्य प्रतिपुरोन उदा आएमे एतसे तसोर्य प्रतिपूरो न उदेस्तोमेरेतरेरे वै प्र नितय वरुणा वोचो न आगसो अमणे अग्नए प्रण मित्रा वरुणा वोचो न आगसो अमे अग्नए प्रणो मित्राय वरुणाय वोचो आगसो अध्यम्ने अग्नये च विनसहस्रनःसहस्रम् ऊं सुरुथो ओरधन्मृता वा आनो वरुणो मित्रोऽः विनः सुरोधो सुरथो रथम्भृता वा आमो वरुणो मित्रो अग्निः यच्छन्तु चन्द्रा उपमन्नो अर्कमानः कामम् पू पुरन्तु स्तवानाः उपमन्नो अर्कमानः कामम् पू पुरन्तु स्तवाना यच्छन्तु चन्द्र उपमन्नो अर्कमानः कामम् ऊपुरन्तु स्तवना उद्वे एभगो अविश्वचक्षुः साधारणस्सूर्जो मानुषाणाम् उद्वे एभगो अविश्वचक्षुः साधा आरणसूर्ज मानुषाणाम् उद्वे एशुभगो अविश्वचक्षाः साधा अरणसूर्ज क्षुर्मुस देव चर्मे वयस्यक्तमासी चक्षुर्मुस वरुणस्य चर्मे वयस्यक्तमासी चक्षुर्म्स मित्रस्य वरुणस्य देस्र्े वय सव्यक्तमासी मित्रस्य वरुणस्य सेर्मे वयस्यक्तमा आंसी बुद्वी प्रसवीता नवसूर्यस्य उद्वैधिप्रसविता जनाना महान केतुर्न नवसूर्यस्य उद्वैधिप्रसविता जनाना महान केतुर्न नवसूर्यस्य उद्वैधिप्रसविता जनाना महान केतुर्न नवसूर्यस्य उद्वे एति प्रसवित जनानाम् महान् केतुरर्णव सूर्यस्य समानम् चक्रम् पर्या विवृत्संयदे एतसो वहति धूरुषु युक्तः समानम् चक्रम् पर्या विवृत्संदे एतसो वहति धूरुषु युक्तः समानम् चक्रम् पर्याविवृत्संदे एतसो वहति धूर्षु युक्तः विभ्राजमान उषसा अमुपस्था द्रेभैरुदेत्यनुमध्यमानः विभ्राजमान उषसा आमुपस्था द्रेभैरुदेत्यनुमज्यमानः विभ्राजमान उषसा आमुपस्था द्रेवैरुदे च नुमज्यमानः एष मे एदेवः सविता च्छन्दयः समानम् न प्रमिणाति धाम मे सविता च छन्दयः समानम् न प्रमिनाति धाम दिवो रुक्म उरु चक्षा दूरे अर्धस्तरनिर्भाजमानः दिवो रुक्म উরোচক্ছা উদে এদে দোরে আর্ধাস্তারা নের্ভ্রা জমানহা দি঵ো রোক্মা উরোচক্ছা উদে এদে দোরে अर्धस्तर निर्भ्रजमाजना सूर्य प्रसूत अयन गृणव पासी नूनम जना सूर्य प्रसूत अयनर्धन यत्रा आचक्रुरमृता अगातुमस्मै स्येना नदीयन्नन्वेति पाथः यत्रा आचक्रुरमृता आगातुमस्मै श्ये नो नदीयन्वन्वेति पाथः यत्रा आचक्रुरमृता आगातुमस्यैष्ये नो नदीयन्नन्वेति पाथः यत्रा आचक्रुरमृता आगातुमस्यै श्येनो ्येनो नदीयन्नन्वेतिपातः ओम् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् ओम् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्